श्री गणेशाय नमः। श्री गणेश स्तोत्रम्। देवर्षै ऊचुः नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः। व्यासभ्रात्रे शुकस्यैव पितृभ्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्तेति स्वतत्तः पालकाय वै तमसा सर्वसंहर्ते गणेशाय नमो नमः। सुकृते पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाचर्यं कृतं विभो। हते दैत्येऽधुना कृष्णं जगत्सन्तोषमेष्यति। स्वाहा स्वधायुतं पूर्णं स्वधर्मस्तं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं तेषां प्राप्ताद्विगज्वराः। कर्णौ सम्पीड्य गणपचरणे शीर्षोध्वनिः। मधुरः प्रकृतस्तैस्तु येन तुष्टो गजाननः। तानुवाच मदीयाये भक्ता परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं तथा। तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम्। एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा शतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः। पिता पराशरस्तस्य माता वैवत्सला प्रभु। शोकसागरमग्नौ तौ श्रुत्वा वार्तां निपेततुः। ततः कारुणिको देवस्तयोश्चित्तप्रकाशकः योगशान्तिमयं ज्ञानं बोधयामास शाश्वतं। मूर्तिं मदीयां वै कृत्वा संस्थाप्य ब्राह्मणैः सह तस्याः पूजा प्रकर्तव्या भवद्भ्यां नित्यमादरात्। देहव्यापारिता तत्र कर्तव्या हृदि शान्तिदम्। योगरूपधरं दृष्ट्वा कालमाक्रमतं सदा। एवमुक्त्वा हृदयस्थोऽसौ गणेशोऽन्तर्दधे ततः। कृतवन्तौ महाभागौ तथा दक्षसु योगिनौ। अचला स्थापिता मूर्तिः सिद्धिदा सा भवत्परा। दर्शनान्मोक्षदा दक्षं सकामानां प्रकामदा। एतत्ते कथितं सर्वं गजासुरवधाश्रितं। चरितं गणनाथस्य सर्वपापहरं शुभं। यः शृणोति नरो भक्त्या पठेद्वा तु प्रजापते। तस्मै भुक्तिप्रदं पूर्णं मुक्तिदं प्रभविष्यति। श्री एकदन्तगणेश स्तोत्रम्। नमस्ते गजवक्त्राय गणेशाय नमो नमः। अनन्तानन्दभोक्त्रे वै ब्रह्मणे ब्रह्मरूपिणे
आदिमध्यान्तहीनाय चराचरमयायते अनन्तोदरसंस्थाय नाभिशेषाय ते नमः। कर्ते पात्रे च संहर्ते त्रिगुणानामधीश्वर सर्वसत्ताधरायैव निर्गुणाय नमो नमः। सिद्धिबुद्धिपते तुभ्यं सिद्धिबुद्धिप्रदाय च ब्रह्मभूताय देवेश सगुणाय नमो नमः। परशुदधते तुभ्यं कमलेन प्रशोभिने पाशाभयधरायैव महोदर नमो नमः। मूषकारूढदेवाय मूषकध्वजिने नमः। आदिपूज्याय शर्वाय सर्वपूज्याय ते नमः। गुणसंयुक्तकायाय निर्गुणात्मकमस्तक तयोरभेदरूपेण चैकदन्ताय ते नमः। वेदान्तागोचरायैव वेदान्तालभ्यकाय ते योगाधीशाय वै तुभ्यं ब्रह्माधीशाय ते नमः। अपारगुणधरायानन्त मायाप्रचालक नानावतारभेदाय शान्तिदाय नमो नमः। वयं धन्य यैर्दृष्टो गणनायकः ब्रह्मभूयमयः साक्षात् प्रत्यक्षं पुरतः स्थितः। एवं स्तुत्वा प्रहर्षेण न नृतुर्भक्तिसंयुताः शास्त्रुनेत्रान् सरोमाञ्चान् दृष्ट्वा तान् दुण्डिरब्रवीत्। एकदन्त उवाच वरं वृणुत देवेशा मुनयश्च यथेप्सितं दास्यामि तं न सन्देहो भवेद्यद्यपि दुर्लभः। भवत्कृतं मदीयं यत् स्तोत्रं सर्वार्थदं भवेत्। पठते शृण्वते देवा नानासिद्धिप्रदं द्विजा शत्रुनाशकरं चैवान्ते स्वानन्दप्रदायकं पुत्रपौत्रादिकं सर्वं लभते पाठतो नरः। श्रीवक्रतुण्डगणेशकवचं मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः। त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति। हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः। जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः। स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ। करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः। मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः। जघनं पार्वतीपुत्रः शक्तिनी पातु पाशभृत्। जानुनी जगतां नाथो जङ्घे मूषकवाहनः। पादौ पद्मासनः पातु पादाधो दैत्यदर्पः। एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः। पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः। वज्रतस्तिष्ठितो वापि जाग्रतः स्वपतोष्णतः। चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः। इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत्। सिन्दूररक्तः कुसुमैर्दुर्वया पूज विघ्नपं। राजा राजसुतो राज पत्नी मन्त्री कुलं चलं। तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः। समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत्। धनधान्यसमृद्धिः स्यात् तस्य नाश यत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः
षडन्यासपूर्वकं भूत्वा तदन्ते विधिवदष्ट द्रव्यं पयोधृतं यं यं काममभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठति भुवि मानवः भवेदव्याहतैश्वर्यः सः गणेशप्रसादतः। नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः। व्यासभ्रात्रे शुकस्यैव पितृभ्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्तेति स्वतत्तः पालकाय वै तमसा सर्वसंहर्ते गणेशाय नमो नमः। सुकृते पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक। विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाचर्यं कृतं विभो। हते दैत्येऽधुना कृष्णं जगत्सन्तोषमेष्यति। स्वाहा स्वधायुतं पूर्णं स्वधर्मस्तं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं तेषां प्राप्ताद्विगज्वराः। कर्णौ सम्पीड्य गणप चरणे शीर्षोध्वनिः मधुरः प्रकृतस्तैस्तु येन तुष्टो गजाननः। तानुवाच मदीयाये भक्ता परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं तथा। तेभ्योऽहं परमप्रीतो दास्यामि मनसि स्थिताम्। एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा शतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः। पिता पराशरस्तस्य माता वै वत्सला प्रभु। शोकसागरमग्नौ तौ श्रुत्वा वार्तां निपेततुः। ततः कारुणिको देवस्तयोश्चित्तप्रकाशकः योगशान्तिमयं ज्ञानं बोधयामास शाश्वतं। मूर्तिं मदीयां वै कृत्वा संस्थाप्य ब्राह्मणैः सह तस्याः पूजा प्रकर्तव्या भवद्भ्यां नित्यमादरात्। देहव्यापारिता तत्र कर्तव्या हृदि शान्तिदम्। योगरूपधरं दृष्ट्वा कालमाक्रमतं सदा। एवमुक्त्वा हृदयस्थोऽसौ गणेशं तर्दधे ततः। कृतवन्तौ महाभागौ तथा दक्षसु योगिनौ अचला स्थापिता मूर्तिः सिद्धिदासा भवत्परा। दर्शनान्मोक्षदा दक्षं सकामानां प्रकामदा। एतत्ते कथितं सर्वं गजासुरवधाश्रितं चरितं गणनाथस्य सर्वपापहरं शुभं। यः शृणोति नरो भक्त्या पठेद्वा तु प्रजापते
तस्मै भुक्तिप्रदं पूर्णं मुक्तिदं प्रभविष्यति। श्री एकदन्तगणेशस्तोत्रम्। नमस्ते गजवक्त्राय गणेशाय नमो नमः। अनन्तानन्दभोक्त्रे वै ब्रह्मणे ब्रह्मरूपिणे आदिमध्यान्तहीनाय चराचरमयायते अनन्तोदरसंस्थाय नाभिशेषाय ते नमः। कर्ते पात्रे च संहर्ते त्रिगुणानामधीश्वर सर्वसत्ताधरायैव निर्गुणाय नमो नमः। सिद्धिबुद्धिपते तुभ्यं सिद्धिबुद्धिप्रदाय च ब्रह्मभूताय देवेश सगुणाय नमो नमः। परशुदधते तुभ्यं कमलेन प्रशोभिने पाशाभयधरायैव महोदर नमो नमः। मूषकारूढदेवाय मूषकध्वजिने नमः। आदिपूज्याय शर्वाय सर्वपूज्याय ते नमः। गुणसंयुक्तकायाय निर्गुणात्मकमस्तक तयोरभेदरूपेण चैकदन्ताय ते नमः। वेदान्तागोचरायैव वेदान्तालभ्यकाय ते योगाधीशाय वै तुभ्यं ब्रह्माधीशाय ते नमः। अपारगुणधरायानन्त मायाप्रचालक नानावतारभेदाय शान्तिदाय नमो नमः। वयं धन्य यैर्दृष्टो गणनायकः ब्रह्मभूयमयः साक्षात् प्रत्यक्षं पुरतः स्थितः। एवं स्तुत्वा प्रहर्षेण न नृतुर्भक्तिसंयुताः शास्त्रुनेत्रान् सरोमाञ्चान् दृष्ट्वा तान् दुण्डिरब्रवीत्। एकदन्त उवाच वरं वृणुत देवेशा मुनयश्च यथेप्सितं दास्यामि तं न सन्देहो भवेद्यद्यपि दुर्लभः। भवत्कृतं मदीयं यत् स्तोत्रं सर्वार्थदं भवेत्। पठते शृण्वते देवा नानासिद्धिप्रदं द्विजा शत्रुनाशकरं चैवान्ते स्वानन्दप्रदायकं पुत्रपौत्रादिकं सर्वं लभते पाठतो नरः। श्रीवक्रतुण्डगणेशकवचम्। मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः। त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति। हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः। जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः। स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ। करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः। मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः। जघनं पार्वतीपुत्रः शक्तिनी पातु पाशभृत्। जानुनी जगतां नाथो जङ्घे मूषकवाहनः। पादौ पद्मासनः पातु पादाधो दैत्यदर्पः। एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः। पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः। वज्रतस्तिष्ठितो वापि जाग्रतः स्वपतोष्णतः। चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः। इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत्। सिन्दूररक्तः कुसुमैर्दुर्वया पूज विघ्नपम्। राजा राजसुतो राज पत्नी मन्त्री कुलं चलं। तस्यावश्यं भवेद्वश्यं
विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नाश यत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडन्यासपूर्वकं भूत्वा तदन्ते विधिवदष्ट द्रव्यं पयोधृतं यं यं काममभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः सह गणेशप्रसादतः। नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः। व्यासभ्रात्रे शुकस्यैव पितृभ्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्तेति स्वतत्तः पालकाय वै तमसा सर्वसंहर्ते गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाचर्यं कृतं विभो हते दैत्येऽधुना कृष्णं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्तं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं तेषां प्राप्ताद्विगज्वराः कर्णौ सम्पीड्य गणप चरणे शीर्षोध्वनिः मधुरः प्रकृतस्तैस्तु येन तुष्टो गजाननः तानुवाच मदीयाये भक्ता परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं तथा तेभ्योऽहं परमप्रीतो दास्यामि मनसीप्सिताम् एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा शतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः पिता पराशरस्तस्य माता वैवत्सला प्रभु शोकसागरमग्नौ तौ श्रुत्वा वार्तां निपेततुः ततः कारुणिको देवस्तयोश्चित्तप्रकाशकः योगशान्तिमयं ज्ञानं बोधयामास शाश्वतं मूर्तिं मदीयां वै कृत्वा संस्थाप्य ब्राह्मणैः सह तस्याः पूजा प्रकर्तव्या भवद्भ्यां नित्यमादरात् देहव्यापारिता तत्र कर्तव्या हृदि शान्तिदं योगरूपधरं दृष्ट्वा कालमाक्रमतं सदा एवमुक्त्वा हृदयस्थोऽसौ गणेशं तर्दधे ततः कृतवन्तौ महाभागौ तथा दक्षसु योगिनौ अचला स्थापिता मूर्तिः सिद्धिदासा भवत्परा दर्शनान् मोक्षदा दक्षं
सकामानां प्रकामदा एतत्ते कथितं सर्वं गजासुरवधाश्रितं चरितं गणनाथस्य सर्वपापहरं शुभं यः शृणोति नरो भक्त्या पठेद्वा तु प्रजापते तस्मै भुक्तिप्रदं पूर्णं मुक्तिदं प्रभविष्यति। श्री एकदन्त गणेश स्तोत्रम्। नमस्ते गजवक्त्राय गणेशाय नमो नमः। अनन्तानन्दभोक्त्रे वै ब्रह्मणे ब्रह्मरूपिणे आदिमध्यान्तहीनाय चराचरमयायते अनन्तोदरसंस्थाय नाभिशेषाय ते नमः। कर्ते पात्रे च संहर्ते त्रिगुणानामधीश्वर सर्वसत्ताधरायैव निर्गुणाय नमो नमः। सिद्धिबुद्धिपते तुभ्यं सिद्धिबुद्धिप्रदाय च ब्रह्मभूताय देवेश सगुणाय नमो नमः। परशुदधते तुभ्यं कमलेन प्रशोभिने पाशाभयधरायैव महोदर नमो नमः। मूषकारूढदेवाय मूषकध्वजिने नमः। आदिपूज्याय शर्वाय सर्वपूज्याय ते नमः। गुणसंयुक्तकायाय निर्गुणात्मकमस्तक तयोरभेदरूपेण चैकदन्ताय ते नमः। वेदान्तागोचरायैव वेदान्तालभ्यकाय ते योगाधीशाय वै तुभ्यं ब्रह्माधीशाय ते नमः। अपारगुणधरायानन्त मायाप्रचालक नानावतारभेदाय शान्तिदाय नमो नमः। वयं धन्य यैर्दृष्टो गणनायकः ब्रह्मभूयमयः साक्षात् प्रत्यक्षं पुरतः स्थितः। एवं स्तुत्वा प्रहर्षेण न नृतुर्भक्तिसंयुताः शास्त्रुनेत्रान् सरोमाञ्चान् दृष्ट्वा तान् दुण्डिरब्रवीत्। एकदन्त उवाच वरं वृणुत देवेशा मुनयश्च यथेप्सितं दास्यामि तं न सन्देहो भवेद्यद्यपि दुर्लभः। भवत्कृतं मदीयं यत् स्तोत्रं सर्वार्थदं भवेत्। पठते शृण्वते देवा नानासिद्धिप्रदं द्विजा शत्रुनाशकरं चैवान्ते स्वानन्दप्रदायकं पुत्रपौत्रादिकं सर्वं लभते पाठतो नरः। श्रीवक्रतुण्डगणेशकवचं मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः। त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति। हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः। जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः। स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ। करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः। मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः। जघनं पार्वतीपुत्रः शक्तिनी पातु पाशभृत्। जानुनी जगतां नाथो जङ्घे मूषकवाहनः। पादौ पद्मासनः पातु पादाधो दैत्यदर्पः। एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः। पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः। वज्रतस्तिष्ठितो वापि जाग्रतः स्वपतोष्णतः। चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः।
इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दुर्वया पूज्य विघ्नपम् राजा राजसुतो राज पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नाश यत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडन्यासपूर्वकं भूत्वा तदन्ते विधिवदष्ट द्रव्यं पयोधृतं यं यं काममभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः सह गणेशप्रसादतः। नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः। व्यासभ्रात्रे शुकस्यैव पितृभ्याय नमो नमः। अनादिगणनाथाय स्वानन्दावासिने नमः। रजसा सृष्टिकर्तेति स्वतत्तः पालकाय वै तमसा सर्वसंहर्ते गणेशाय नमो नमः। सुकृतेः पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः। स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः। वक्रतुण्डाय धीराय चैकदन्ताय ते नमः। त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाचर्यं कृतं विभो हते दैत्येऽधुना कृष्णं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्तं भविष्यति। एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं तेषां प्राप्ताद्विगज्वराः कर्णौ सम्पीड्य गणप चरणे शीर्षोध्वनिः मधुरः प्रकृतस्तैस्तु येन तुष्टो गजाननः तानुवाच मदीयाये भक्ता परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं तथा तेभ्योऽहं परमप्रीतो दास्यामि मनसि स्थिताम् एतादृशं प्रियं मे च मननं नात्र संशयः। एवमुक्त्वा शतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः पिता पराशरस्तस्य माता वैवत्सला प्रभु शोकसागरमग्नौ तौ श्रुत्वा वार्तां निपेततुः ततः कारुणिको देवस्तयोश्चित्तप्रकाशकः योगशान्तिमयं ज्ञानं बोधयामास शाश्वतं मूर्तिं मदीयां वै कृत्वा संस्थाप्य ब्राह्मणैः सह तस्याः पूजा प्रकर्तव्या भवद्भ्यां नित्यमादरात् देहव्यापारिता तत्र कर्तव्या हृदि शान्तिदम् योगरूपधरं दृष्ट्वा कालमाक्रमतं सदा
एवमुक्त्वा हृदयस्थोऽसौ गणेशोऽन्तर्दधे ततः कृतवन्तौ महाभागौ तथा दक्षसु योगिनौ अचला स्थापिता मूर्तिः सिद्धिदा सा भवत्परा दर्शनान्मोक्षदा दक्षां सकामानां प्रकामदा एतत्ते कथितं सर्वं गजासुरवधाश्रितं चरितं गणनाथस्य सर्वपापहरं शुभं यः शृणोति नरो भक्त्या पठेद्वा तु प्रजापते तस्मै भुक्तिप्रदं पूर्णं मुक्तिदं प्रभविष्यति। श्री एकदन्तगणेशस्तोत्रम्। नमस्ते गजवक्त्राय गणेशाय नमो नमः। अनन्तानन्दभोक्त्रे वै ब्रह्मणे ब्रह्मरूपिणे आदिमध्यान्तहीनाय चराचरमयायते अनन्तोदरसंस्थाय नाभिशेषाय ते नमः। कर्ते पात्रे च संहर्ते त्रिगुणानामधीश्वर सर्वसत्ताधरायैव निर्गुणाय नमो नमः। सिद्धिबुद्धिपते तुभ्यं सिद्धिबुद्धिप्रदाय च ब्रह्मभूताय देवेश सगुणाय नमो नमः। परशुदधते तुभ्यं कमलेन प्रशोभिने पाशाभयधरायैव महोदर नमो नमः। मूषकारूढदेवाय मूषकध्वजिने नमः। आदिपूज्याय शर्वाय सर्वपूज्याय ते नमः। गुणसंयुक्तकायाय निर्गुणात्मकमस्तक तयोरभेदरूपेण चैकदन्ताय ते नमः। वेदान्तागोचरायैव वेदान्तालभ्यकाय ते योगाधीशाय वै तुभ्यं ब्रह्माधीशाय ते नमः। अपारगुणधरायानन्त मायाप्रचालक नानावतारभेदाय शान्तिदाय नमो नमः। वयं धन्य यैर्दृष्टो गणनायकः ब्रह्मभूयमयः साक्षात् प्रत्यक्षं पुरतः स्थितः। एवं स्तुत्वा प्रहर्षेण न नृतुर्भक्तिसंयुताः शास्त्रुनेत्रान् सरोमाञ्चान् दृष्ट्वा तान् दुण्डिरब्रवीत्। एकदन्त उवाच वरं वृणुत देवेशा मुनयश्च यथेप्सितं दास्यामि तं न सन्देहो भवेद्यद्यपि दुर्लभः। भवत्कृतं मदीयं यत् स्तोत्रं सर्वार्थदं भवेत्। पठते शृण्वते देवा नानासिद्धिप्रदं द्विजा शत्रुनाशकरं चैवान्ते स्वानन्दप्रदायकं पुत्रपौत्रादिकं सर्वं लभते पाठतो नरः। श्रीवक्रतुण्डगणेशकवचम्। मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः। त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति। हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः। जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः। स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ। करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः। मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः। जघनं पार्वतीपुत्रः शक्तिनी पातु पाशभृत्। जानुनी जगतां नाथो जङ्घे मूषकवाहनः। पादौ पद्मासनः पातु पादाधो दैत्यदर्पः। एकदन्तोग्रतः पातु
पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः वज्रतस्तिष्ठितो वापि जाग्रतः स्वपतोष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दुर्वया पूज्य विघ्नपम् राजा राजसुतो राज पत्नी मंत्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्य समृद्धि स्यात् तस्य नाश यत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडन्यासपूर्वकं भूत्वा तदन्ते विधिवदष्ट द्रव्यं पयोधृतं यं यं काममभिध्यायन् कुरुते कर्म किंचन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः सह गणेशप्रसादतः। नमस्ते गजवक्त्राय गजाननस्वरूपिणे पराशरसुतायैव वत्सलासूनवे नमः व्यासभ्रात्रे शुकस्यैव पितृभ्याय नमो नमः अनादिगणनाथाय स्वानन्दावासिने नमः रजसा सृष्टिकर्तेति स्वतत्तः पालकाय वै तमसा सर्वसंहर्ते गणेशाय नमो नमः सुकृते पुरुषस्यापि रूपिणे परमात्मने बोधाकाराय वै तुभ्यं केवलाय नमो नमः स्वसंवेद्याय देवाय योगाय गणपाय च शान्तिरूपाय तुभ्यं वै नमस्ते ब्रह्मनायक विनायकाय वीराय गजदैत्यस्य शत्रवे मुनिमानसनिष्ठाय मुनीनां पालकाय च देवरक्षकरायैव विघ्नेशाय नमो नमः वक्रतुण्डाय धीराय चैकदन्ताय ते नमः त्वयायं निहतो दैत्यो गजनामा महाबलः ब्रह्माण्डे मृत्युसंहीनो महाचर्यं कृतं विभो हते दैत्येऽधुना कृष्णं जगत्सन्तोषमेष्यति स्वाहा स्वधायुतं पूर्णं स्वधर्मस्थं भविष्यति एवमुक्त्वा गणाधीश सर्वे देवर्षयस्ततः प्रणम्य तूष्णीभावं तेषां प्राप्ताद्विगज्वराः कर्णौ सम्पीड्य गणप चरणे शीर्षोध्वनिः मधुरः प्रकृतस्तैस्तु येन तुष्टो गजाननः तानुवाच मदीयाये भक्ता परमभाविताः तैश्च नित्यं प्रकर्तव्यं भवद्भिर्नमनं तथा तेभ्योऽहं परमप्रीतो दास्यामि मनसि स्थिताम् एतादृशं प्रियं मे च मननं नात्र संशयः एवमुक्त्वा शतान् सर्वान् सिद्धिबुद्ध्यादिसंयुतः अन्तर्दधे ततो देवा मनुयः स्वस्थलं ययुः पिता पराशरस्तस्य माता वैवत्सला प्रभु शोकसागरमग्नौ तौ श्रुत्वा वार्तां निपेततुः ततः कारुणिको देवस्तयोश्चित्तप्रकाशकः योगशान्तिमयं ज्ञानं बोधयामास शाश्वतं मूर्तिं मदीयां वै कृत्वा
संस्थाप्य ब्राह्मणैः सह तस्याः पूजा प्रकर्तव्या भवद्भ्यां नित्यमादरात्। देहव्यापारिता तत्र कर्तव्या हृदि शान्तिदम्। योगरूपधरं दृष्ट्वा कालमाक्रमतं सदा। एवमुक्त्वा हृदयस्थोऽसौ गणेशं तर्दधे ततः। कृतवन्तौ महाभागौ तथा दक्षसु योगिनौ। अचला स्थापिता मूर्तिः सिद्धिदा सा भवत्परा। दर्शनान्मोक्षदा दक्षं सकामानां प्रकामदा। एतत्ते कथितं सर्वं गजासुरवधाश्रितं। चरितं गणनाथस्य सर्वपापहरं शुभं। यः शृणोति नरो भक्त्या पठेद्वा तु प्रजापते। तस्मै भुक्तिप्रदं पूर्णं मुक्तिदं प्रभविष्यति। श्री एकदन्तगणेशस्तोत्रम्। नमस्ते गजवक्त्राय गणेशाय नमो नमः। अनन्तानन्दभोक्त्रे वै ब्रह्मणे ब्रह्मरूपिणे। आदिमध्यान्तहीनाय चराचरमयायते। अनन्तोदरसंस्थाय नाभिशेषाय ते नमः। कर्ते पात्रे च संहर्ते त्रिगुणानामधीश्वर। सर्वसत्ताधरायैव निर्गुणाय नमो नमः। सिद्धिबुद्धिपते तुभ्यं सिद्धिबुद्धिप्रदाय च। ब्रह्मभूताय देवेश सगुणाय नमो नमः। परशुदधते तुभ्यं कमलेन प्रशोभिने। पाशाभयधरायैव महोदर नमो नमः। मूषकारूढदेवाय मूषकध्वजिने नमः। आदिपूज्याय शर्वाय सर्वपूज्याय ते नमः। गुणसंयुक्तकायाय निर्गुणात्मकमस्तक। तयोरभेदरूपेण चैकदन्ताय ते नमः। वेदान्तागोचरायैव वेदान्तालभ्यकाय ते। योगाधीशाय वै तुभ्यं ब्रह्माधीशाय ते नमः। अपारगुणधरायानन्त मायाप्रचालक। नानावतारभेदाय शान्तिदाय नमो नमः। वयं धन्य यैर्दृष्टो गणनायकः। ब्रह्मभूयमयः साक्षात् प्रत्यक्षं पुरतः स्थितः। एवं स्तुत्वा प्रहर्षेण न नृतुर्भक्तिसंयुताः। शास्त्रुनेत्रान् सरोमाञ्चान् दृष्ट्वा तान् दुण्डिरब्रवीत्। एकदन्त उवाच वरं वृणुत देवेशा मुनयश्च यथेप्सितं। दास्यामि तं न सन्देहो भवेद्यद्यपि दुर्लभः। भवत्कृतं मदीयं यत् स्तोत्रं सर्वार्थदं भवेत्। पठते शृण्वते देवा नानासिद्धिप्रदं द्विजा। शत्रुनाशकरं चैवान्ते स्वानन्दप्रदायकं। पुत्रपौत्रादिकं सर्वं लभते पाठतो नरः। श्रीवक्रतुण्डगणेशकवचं मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः। त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति। हेरम्बो रक्षतु घ्राणं मुखं पातु गजाननः। जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः। स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ। करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः। मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः।
जघनं पार्वतीपुत्रः शक्तिनी पातु पाशभृत् जानुनी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः वज्रतस्तिष्ठितो वापि जाग्रतः स्वपतोष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दुर्वया पूज्य विघ्नपं राजा राजसुतो राज पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान्यसमृद्धिः स्यात् तस्य नाश यत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडन्यासपूर्वकं भूत्वा तदन्ते विधिवदष्ट द्रव्यं पयोधृतं यं यं काममभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः सह गणेशप्रसादतः।